ఓం గణానాం త్వాహా గణపతిం భవామహే కవిం కవీనాం ఉపమష్టమస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన్ శృణ్వన్నోతి విశ్వేదసాధనం శ్రీమన్మహాగణాధిపతయే నమః. ఓం నమో భగవతే రుద్రాయ నమస్తే రుద్రమణ్యవతో త్రిశభే నమః. నమస్తే అస్తు ధన్మనే బాహువ్యామృతే నమః. యాత హితు శివతమా శివం బోధేతనుః శివాచరమ్యాఘాతవతయానో రుద్రములయా యాతే రుద్రశివాదనోరా ఘోరా పాపకాశిని తయానస్తనువాసంతమయా గిరిశంతావచాకటీః యాముషం గిరిశంతహస్తే హర్యస్తవే శివాంగిరిత్తదాంగురుమాశంసే పురుషం జగతో శివేన వదసాత్మా గిరిశాష్టావదామసే సుమనాసతోః అద్యవో తథాధిభక్తా ప్రథమోధేభ్యోభిషకోః అహేగం ధసర్వాన్ జంబహ్యः సర్వాష్టయాతు ధాన్యః असौ यस्रामो वर्णमुतमं प्रस्मङ्गलः एजेमागुं भद्रावतो दक्षश्चदां सहस्रतो वैशाखुं मेळहीमहे असौ यो वनस्पतिनीलग्रीवो विलोहितः उदैनं गोपादुषण्मुदुषण्मुधार्यः उदैनं विष्माभूतानिष्टो मृळयातिनः नमोऽस्तु नीलग्रीवागतस्राक्षाय मीरुषे अधोजोऽस्य तत्मान्मोहं देव्यो करन्नमः प्रमुखष्टधन्मना विहोयान्निहोद्याम्याष्टते परातापगवो पपाः सहस्राक्षशते तु देहे शीर्षुल्यानां मुखाशिवो नः सुमनावभा युद्धं तनुःकवर्दिनो विशल्योपानभागुन्मुताः अनेशन्नस्येषमा भूर्यस्य सङ्गतिः याते रुष्मीमि हृष्टमहस्ते पपोवथेतनुः तयास्मान्यक्षया परिभुजाः नमस्ते अस्तागुदाशानाततागतृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्मने अस्मिन्निदेहितं वोम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवागत्रयम्बगागत्र पुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. ओं नमो हिरण्यवाहभीसेनान्हीदिशां च वदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां वदये नभो नभो तस्मिङ्गठायातु श्रीमते पथीनां वदये नभो नभो मम्लुषाया विंशातिनेन्धानां वदये नभो नभो टकुभाया निषङ्गिने स्थेनानां वदये नभो नभो निषङ्गिने श्रुतिमते तस्कराणां वदये नभो नभो वञ्जते परिवञ्जते स्तायूनां वदये नभो नभो निचेरभे परिचयान्यानां वदये नभो नभो सद्यो वृष्णतां वदये नभो नभो समध्यो नक्तञ्जरभ्यः प्रकुन्दानां वदये नभो नभो वोष्णीजने गिरिचयाय कुकुलुष्टानां वदये नभो नभो समभ्यो धन्वाविन्दष्टवो नभो आधन्वानेभ्यः पतिदानेन्दष्टवो नभो आयुस्संव्यो वसतुं नभो आसीने विष्टयानीन्दष्टवो नभो दागद्युन्दष्टभो नभो दावद्युन्दष्टभो नभो सभाभ्यः सभापतिं व्यष्टभो नभोऽश्वेभ्यो अश्वपतिं व्यष्टभो नमः. ॐ नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्ध्याय च कोल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च आराध्याय च नमः शप्याय च पेन्याय च नमः सेकत्याय च प्रहाख्याय च नमः हिरण्याय च प्रबध्याय च नमः किकुंधिराय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो घोष्ट्याय च गुरोख्याय च नमः स्थलिकाय च गेह्याय च कक्वधेष्टाय च नमो धाजासनिभेष्पाय च नमः फागुन्दुभ्याय च रसस्याय च नमः शुप्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः भूर्याय च सूर्याय च पुण्यसिद्ध्याय च नमोपगुरुनमाया नमो विघ्नते नमाक्किधते च प्रक्किधते च विरोधेभ्यो देवानागुमुधेभ्यो दक्षिणक्केभ्यामि भक्तेभ्यः द्रापे अन्नदस्पते दरिद्रन्नीललोकिता येषां पुरुषाणमेषां पशूनां भेर्मान् होमो येषां किञ्चनाममतोः या ते रुद्रशिवा विश्वाः भेषति शिवा रुद्रस्य भेषति तया नोमुडधीवसे विभागुं रुद्राया तमसे कपर्दिने क्षयद्भैरागतश्महस्मे ते यस्तोः रक्षाचनोदिजाष्टः दिवर्ह आह स्तोहत्युतं वर्तसदो युवानो बृहन्नवे मा रुद्रस्तवानोऽह्नन्ते
अस्मिन्नेव बन्धु सेनाः परिणे रुद्रस्य परित्वेदस्याधुर्मतीर्घायोः अवस्तुरानोष्टमेद्वस्तोकायतनयाय हृदया नीढुष्टमशिवो नः सुमनावमा बिभ्रदागहि विकिरतविलोहितः नमस्ते अस्तु भगवः सहस्राणि सहस्रदा भावुकोस्तव हेतयः तासामिषानो भगवत्पराशिना मुखाकृतिः सहस्राणि सहस्रतो ये रुद्रादिभूम्यां धेषाकुं सहस्र योजने मदन्मानि धन्मसि नमो रुद्रेभ्यो देवसंज्ञां येऽन्तरिक्षे दिविशेषामन्नम्माथो दशप्राचीर्दशा दक्षिणादशा द्वेष्टिदं भोजं भेददामि ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्नवतो दशभे नमः नमस्ते अस्तु धन्मने बाहुव्यामृते नमः यातयितुः शिवतमा शिवं बपोधे तनुः शिवाचरम्याघातवतया नो रुद्रमुलया याते रुद्रशिवातनोरा घोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्तावचाकटीः यामुषं गिरिशन्तहस्ते विपर्यस्तवे शिवाङ्गिरित्यताङ्गुरुमाशंसे पुरुषं जगतो शिवेन तथात्मा गिरिशाष्टावदामसे सुमनासतोः अद्यवो तथाधिभक्ता प्रथमोऽधेभ्योऽभिषकोः अहीकं सर्वान् जम्बह्यः सर्वाष्टयातु धान्यः असौ यस्रामो वर्णमुतमं प्रस्मङ्गलः एते मागुं भद्रावतो चक्षुष्टदां सहस्रतो वैशाखुं मेळयीमहे असोजो वनस्पतिनीलग्रीवो विलोहितः उदयनं गोपादुषण्णुधार्यः उदयनं विष्माभूतानिष्टो मृळयातिनः नमोऽस्तु नीलग्रीवागतास्राक्षाय मीरुषे अधोजोऽस्य तत्मान्मोहं देव्यो करन्नमः प्रमुखष्टतन्मनाभिहो याज्ञोद्याम्याष्टते प्राता भगवो पपाः सहस्राक्षशतेषु देहे शीर्षुल्यानां मुखाशिवो नः सुमनावभा युज्यं तनुःकपर्दिनो विशल्यो बाणभागुन्मुताः अनेशन्नस्येषमा भूर्यस्य न सङ्गतिः याते रुष्मीमि हृष्टमहस्ते बभोवथे तनुः तयास्मान्यक्षया परिभुजाः नमस्ते अस्तागुदाशाना तथागतुष्णवे उभाभ्यामुतते नमो बाहुव्यां तव धन्मने अस्मिन्निदेहितं वो नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवागत्रयं मगागत्र पुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ओम नमो हिरण्यवाहभीसेनान्हीदिशां च वदये नभो नभो वृक्षेभ्यो अधिकेशेभ्यः पशूनां वदये नभो नभो तस्मिङ्गठायातु श्रीमते पथीनां वदये नभो नभो मम्लुषाया विंध्यातिनेन्धानां वदये नभो नभो टकुभाया निषङ्गिने स्थेनानां वदये नभो नभो निषङ्गिने श्रुतिमते तस्कराणां वदये नभो नभो वञ्जते परिवञ्जते स्तायूनां वदये नभो नभो निचेरभे परिचयान्यानां वदये नभो नभो सद्यो वृष्णतां वदये नभो नभो सुमध्यो नक्तञ्जरभ्यः प्रकुन्दानां वदये नभो नभो वोष्णीजने गिरिचयाय कुकुलुष्टानां वदये नभो नभो सुमभ्यो धन्वाविन्दष्टवो नभो आधन्वानेभ्यपतिदानेन्दष्टवो नभो आयुस्संव्यो वसतुं वष्टवो नभो आसीने विष्टयानीं विष्टभो नभो दागद्युं विष्टभो नभो दावद्युं विष्टभो नभो सभाभ्यः सभापतिं विष्टभो नभोऽश्वेभ्यो अश्वपतिं विष्टभो नमः ॐ शन्नो मित्रः वरुणः शन्नो भवत्पर्यमा शन्नो विष्णोर्शुक्रमः नमो ब्रह्मणे नमस्ते भायो त्वमेवः प्रत्यक्षं ब्रह्मासि त्वमेवः प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद् भक्तारमवतुः अवतु माम् अवतु भक्तारम् ॐ शान्तिः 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 ॐ दक्षं यो रारुणीमहे घातुं विज्ञाय घातुं विज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नोऽस्तुद्विपदे शञ्चतुष्पदे ओम शांति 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 ओम सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै ओम शांति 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 ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय
కాలాగ్నిరుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమన్మహాదేవాయ నమః. భవానీ వెంకటస్వామినే నమః. ఈ వీడియో మీకు నచ్చినట్లయితే ఒక లైక్ కొట్టి మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియచేయండి. ఇలాంటి ఆధ్యాత్మిక వీడియోల కోసం జ్ఞాననిధి భక్తి ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. ధన్యవాదాలు.